गुरु ब्रह्मा गुरु विष्णु गुरुरीव महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने अभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्परां। परम सम्माननीयाः व्यासंति परिवारस्य महामान्याः सदस्याः गुरु सरस्वती संपूर्ण विश्वे प्रसारयितुं पोषयितुं च अस्माकमयं प्रयासः अविच्छिन्नधारया भगवत्याः शारदाम्बिकायाः अपि च भगवतां विद्वज्जनानां कण्ठाश्रिता भारती अस्मान् सदा सर्वदा प्रोत्साहः। अस्माकम् इयं या विजययात्रा तत्र अस्माकं मित्राः महोदय ये तो बहुविध पुरस्कारैः सभाजिताः आसन्, येषां बहूनां काव्यानां गवेषणम् अद्यापि न जातं किन्तु सर्वेषाम् अवगतम् अस्ति। अद्य ये अत्र गवेषकाः सन्ति, नवीनाः छात्राः सन्ति, तेषां कृते अयमेव नवीनः सन्देशः स्यात्। ये तु भुवनेश्वरकर महोदयानां ग्रन्थानामुपरि स्वकीयं गवेषणं कुर्वन्तु कारयन्तु च। अद्य अस्माभिः संयुक्ताः सन्ति खड़गपुर महाविद्यालयस्य वरिष्ठाः संस्कृतसेवकाः आचार्याः कलस्पर्श विद्वांसः साहित्य व्याकरण वेदेषु कृतभूरि परिश्रमः एव आचार्याः अद्य जगमोहन आचार्य महोदयाः अत्र संयुक्ताः सन्ति। ते तु आधारपुरुषरूपेण च कार्यं करिष्यन्ति। अस्माकं सत्त्वसी महोदयाः अपि समागच्छन्ति आशीर्वादार्थम्। अस्माकं संयोजकाः रायगंज विश्वविद्यालयस्य डीन् महोदयाः अपि च दायित्ववाही कुलपति महोदयाः अस्माकं प्रिय कनिष्ठ भ्रातृवर्यः प्रशांत कुमार महला महोदयाः अद्य अस्माभिः संयुक्ताः सन्ति संयोजकत्वेन। दुर्गाधनरथ महोदयाः शृङ्गेरी राज्यस्थ एव समागताः सन्ति। तु वैदिकमङ्गलाचरणार्थम् आं तु इदानीम् अनुरुन्धे दुर्गाधनरथ महोदयाः वैदिकमङ्गलवाक्यम् उपस्थापयन्तु। तदनन्तरं प्रशान्तमहला महोदयाः कार्यक्रमं परिचालयन्तु। सरस्वती महोदया झटित्येव आगच्छन्ति। दुर्गा श्री गुरुभ्यो नमः। हरि ओम। चक्षुषः पितामनसा हि धीरोः घृतमेने अजनन्नं न माने यदेदन्ता अददृहन्त पूर्व आदिद्यावा पृथिवी अप्रथेताम् विश्वकर्मा विमना आद्विहाय धाता विधाता परमोत सन्दृक् तेषामष्टानि शमिषामदन्ति यत्रा सप्तर्षेऽन्पर एकमाहुः यो नः पिता जनिता यो विधाता धामानि वेद भुवनानि विश्वा यो देवानान्नामधा एक एव तग्गुंसं प्रश्नं भुवनायन्त्यन्या। हरिः ओम्। नीलाचलनिवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। वैमान्यः महर्षि राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः सभापतयः, अस्माकं समेषां प्रातस्मरणीयाः आचार्याः, बहूनां विश्वविद्यालयानां कुलपतिचराः,
विश्वायनं भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः छात्रवत्सलाः वाग्मिनः न केवलम् उत्कलप्रदेशस्य समग्रे भारतवर्षे न केवलं भारतवर्षे विश्वेस्मिन् विश्वे येषां ख्यातिः प्रचलिता अस्ति विख्याता अस्ति ते भवन्ति अस्माकं समेषां प्रातस्मरणीयाः गुरवः आचार्याः हरेकृष्ण सत्पथि महोदयाः। भवन्तः जानन्ति ते भवन्ति अस्य कार्यक्रमस्य सभापतयः। तेषाम् आशीर्वादेन वयम् अग्रे गच्छामः। अयं कार्यक्रमः तेषाम् अनुकम्पया प्रचलति इति हेतुः तेषां चरणकमलयोः आदौ अहं प्रणतिततिः विनिवेदयामि। अपि च व्यासश्री परिवार पक्षतः तेषाम् अत्र स्वागतं करोमि। पुनश्च भवन्तः जानन्ति अस्माभिः सह संयोजिताः सन्ति स्वागती वचनार्थम् अस्माकं समेषां प्रियाः कवितल्लजाः प्रसिद्धाः आलङ्कारिकाः न केवलं साहित्यिकाः अपि ते भवन्ति वेदविदः योगविदः अपि। येषां कण्ठे स्वयं सरस्वती निवसति तेषां वाणी कविता माध्यमेन निर्गच्छति ते भवन्ति अस्माकम् आचार्याः प्रमोद चंद्र मिश्र महोदयाः। तेषामपि कार्यक्रमस्य प्रारम्भे व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञताम् अभिनन्दनं च करोमि। तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अद्य अस्माकं ये भवन्ति आधारपुरुषाः अस्माकं समेषां परिचिताः मम कनिष्ठ भ्रातृकल्पाः जगमोहन आचार्य महोदयाः ये भवन्ति खड़गपुर महाविद्यालयस्य संस्कृत विभागस्य वरिष्ठाः अध्यापकाः विभागीय प्रमुखाः च ते अद्य विषयम् उपस्थापयिष्यन्ति। तेषाम् अद्य आलोच्य विषयः वर्तते भुवनेश्वर करकृतिषु गवेषणाधारा इति। अस्माकं ये सर्वे छात्राः गवेषकाः अत्र संयोजिताः सन्ति तेषां कृते अयं विषयः नूतनः इति हेतोः ते सर्वे शृण्वन्तु ध्यानयोगपूर्वकं। तेषां महान् उपकाराय भविष्यति अत्र नास्ति सन्देहस्य लेशः। भवन्तः जानन्ति अस्माकं ये समन्वयकाः ते भवन्ति कवितल्लजाः प्रसिद्धाः आलङ्कारिकाः छात्रवत्सलाः छात्राणां कृते दत्तप्राणाः अस्माकं बुद्धेश्वर षडङ्गी महोदयाः। ते प्रति रविवासरं भारतवर्षस्य कोणानुकोणम् अन्विष्य के कुत्र भवन्ति पंडिताः के कुत्र किं कस्मिन् विषये कार्यं कुर्वन्ति तत्सर्वम् आलोच्य कुत्र केन उपायेन छात्राणाम् उपकारः भविष्यति तदर्थं ते यतमानाः सन्ति। अद्य ते आहूतवन्तः अस्माकं जगमोहन आचार्य महोदयान्। ते अद्य छात्राणाम् उपकारार्थम् अत्र सन्नद्धाः सन्ति इति हेतुः तेषां व्यासश्री परिवार पक्षतः अपि अत्र स्वागतं करोमि साधुवादं विनिवेदयामि। अत्र ये सर्वे उपस्थिताः सन्ति न केवलम् अस्माकं व्यासश्री परिवारस्य इमे सर्वे सदस्याः तत्र बहवः तत्र दुर्गाशरण रथ महोदयाः ये आदौ वैदिक मंगलाचरणं कृतवन्तः शृङ्गेरीतः अस्माभिः सह संयोजिताः सन्ति। झारखण्डतः संयोजिताः सन्ति अस्माकं मम कनिष्ठ भ्रातृकल्पाः गतिकृष्ण पाणिग्राही महोदयाः नारायण प्रसाद दास महोदयाः। पुनश्च केरलतः संयोजिताः सन्ति नारायण नम्बूदरी महोदयाः। तत्र शुभश्री दास महोदयाः अपि अत्र संयोजिताः सन्ति। एतदतिरिक्तं बहवः शोधछात्राः तत्र गवेषकाः मार्गनिर्देशकाः अत्र संयोजिताः सन्ति। इदानीम् अस्माकम् आचार्याः सभापतयः समागताः सन्ति। ते आशीर्वादं दास्यन्ति अस्माकं समेषां कृते। अनन्तरं वयम् अग्रे गच्छामः। यतोहि अद्य अस्माकं प्रमोद चंद्र मिश्र महोदयाः मन्ये न सन्ति इति हेतोः वयम् आशीर्वाद प्राप्त्यर्थं साक्षात् गमिष्यामः अस्माकम् आचार्याणां समीपे। आचार्याः हरेकृष्ण सत्पथि महोदयाः अस्माभिः सह संयोजिताः सन्ति। ते अस्माकं समेषाम् आचार्याः गुरवः प्रातस्मरणीयाः भवन्ति इति हेतोः कार्यक्रमस्य प्रारम्भे तेषाम् आशीर्वादं स्वीकृत्य वयम् अग्रे गच्छामः। आचार्याः। धन्यवादाः प्रशांत महल महोदयाः। सर्वेभ्यः नमो नमः। श्रूयते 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 श्रीमान्। अच्छा भवतु। अद्य अस्माकं परमं सौभाग्यं
यत् व्यासश्री परिवारस्य सर्वेषां सदस्यानां सम्मेलनं भवति। अत्र अस्माकं समन्वयकाः बुद्धेश्वर षडङ्गी महोदयाः ये सम्प्रति तीर्थक्षेत्रे विद्यन्ते ते सर्वत्र योगदानं कुर्वन्ति। व्यासश्री परिवारस्य यथा अभिवृङ्गणं भविष्यति, वृद्धिः भविष्यति, तदर्थं तैः महान् प्रयत्नः क्रियते। पुनश्च अन्ये सदस्याः अपि मया दृष्टाः। तत्र एकं विश्वस्तरीयं सम्मेलनं प्रचलति श्री जगन्नाथ संस्कृत विश्वविद्यालय मध्ये बहवः सदस्याः उपस्थिताः तत्र सन्ति। प्रियतमाः तत्र आचार्य जगमोहन आचार्य महोदयः यथा उक्तं खड़गपुर महाविद्यालये ते अध्यापनं कुर्वन्ति। तेषां विषयः अस्ति पंडित राष्ट्रपति सम्मान प्राप्त पंडित भुवनेश्वर कर विरचित कृतिषु गवेषणाधारा। भवन्तः प्रायशः अनेके जानन्ति भुवनेश्वर कर महोदयम्, अनेके च न जानन्ति। बहुभिः दृष्टः ते दृष्टाः भवेयुः, अन्ये अपि दृष्टाः न स्युः। ते तु महान्तः विद्वांसः कवयः, अतीव सरलाः नम्राः। तत्र नयागढ़ इत्यस्य प्रान्ते ओडगा मण्डले तेषां जन्म। तेषां परिवारः समग्र परिवारः संस्कृतमयः। तेषां सर्वे पुत्राः संस्कृतस्य अध्यापकाः, पुत्रवधवः अपि संस्कृतस्य अध्यापिकाः, कन्या अपि संस्कृतस्य अध्यापिका, जामाता अपि संस्कृतस्य अध्यापिका। सर्वे स्वयमेव संस्कृतस्य आचार्याः आसन्। ते यदा राष्ट्रपति पुरस्कारं प्राप्तवन्तः तस्मिन् समये दूरवाणीं कृत्वा मां सूचितवन्तः यत् सर्वं धनं तिरुपति केन्द्रीय संस्कृत विश्वविद्यालयस्य कृते तैः प्रदत्तम्। तद्धनं तु अस्माकं स्थायी रूपेण सञ्चितं। ततः यत् आगच्छति इंट्रेस्ट आगच्छति तद्वारा पौरोहित्य विभागे वयं वृत्तिदानं कुर्मः। प्रायशः 3-4 छात्राः तत्र सञ्चित धन इंट्रेस्ट द्वारा वृत्तिं प्राप्नुवन्ति। तेषां कृतयः एव चमत्कारितापूर्णाः भवन्ति। पारंपरिक छन्दसा ते स्वकीयां कवितां लिखन्ति। कदाचित् शार्दूल विक्रीडित छन्दसा, कदाचित् श्रद्धरा छन्दसा, कदाचित् शिखरिणी छन्दसा। तादृशाः पंडिताः विद्वांसः कवयः विरलाः एव भवन्ति। ते तु तादृशाः स्वतन्त्र सर्वतन्त्र स्वतन्त्राः कवयः। अतीव रचना शैली अतीव मनोहारिणी भवति। ते सर्वदा सरसतापूर्णं काव्यं विरचन्ति, सर्वदा मधुरतापूर्णं काव्यं विरचयन्ति। यथा जयदेवेन उक्तं सरस कोमल कांत पदावलिं, तथैव पंडित भुवनेश्वर करस्य विभिन्नेषु काव्येषु या पदावली दृश्यते सा भवति सरस कोमल कांत पदावली। अतः भुवनेश्वर मिश्र महोदयाः अस्माकं सर्वेषामेव चिरस्मरणीयाः। सम्प्रति ते न सन्ति, वैकुंठ धाम्नि विराजमानाः सन्ति। अत्र मर्त्य वैकुंठे ते आसन् कवयः।
सम्प्रति सह भवति वैकुंठे कविर्मनीषी परिभू स्वयंभू सहैव तत्र स्वयंभू कविः मनीषिः यथा ब्रह्मा ब्रह्मलोके कविः तथा वैकुंठे अस्माकं भुवनेश्वर कर महोदयः कविर्मनीषी परिभू स्वयंभू। तेषाम् आदर भावः वात्सल्यं स्नेहशीलता अवर्णनीया एव भवति। सर्वदा पितृसुलभ गुणेन सर्वानेव ते पश्यन्ति। अतः तेषां परिवारः न केवलम् उत्कल प्रदेशे अपितु समग्र भारत देशे एकः आदर्शः परिवारः। यदि वयं तेषाम् उपरि अधिकम् अनुसन्धानं करिष्यामः तर्हि तेषां व्यक्तिगत प्रभावः, तेषां परिवारस्य प्रभावः, संस्कृतं प्रति तेषां या श्रद्धा तस्याः श्रद्धायाः प्रभावः अवश्यम् अस्माकम् उपरि एव पतिष्यति। अतः बुद्धेश्वरस्य कृते धन्यवादान् समर्पयामि यत् तैः एवं भूतः एकः विषयः निर्धारितः और विषयस्य उपस्थापनार्थं जहाँ विशेषज्ञः अस्माभिः चितः सोऽपि अपूर्वः विशेषज्ञः सः एव योग्यतमः विशेषज्ञः। कुतः जगमोहन आचार्य महोदयस्य गृहमपि अहं चिन्तयामि तस्मिन्नेव मण्डले नयागर मण्डले तेषां प्रायशः गृहस्य समीपे एव भवेत्, नो चेत् तैः सार्धं तेषां महान् सम्पर्कः अवश्यमेव भवेत्। तत्र अन्ये अपि ये तेषां परिवारस्य सदस्याः कनकनानी भवतु वा दीनबन्धु मिश्र महोदयाः भवन्तु तत्र तु कमललोचनः मया श्रुतः किमपि दुःसंवादः। तदनन्तरं गंगाधरः अनुगुळ मध्ये विद्यते, गंगाधरस्य पत्नी ममापि छात्री विद्यते। ते सर्वे विद्वांसः सर्वे संस्कृतस्य एव सेवकाः सेविकाः विद्यन्ते। भवतु परिवारेण सार्धम् अस्माकं जगमोहन आचार्य महोदयस्य अवश्यं सम्पर्कः भवेत्। अयमेव उत्कृष्टः विषयः अस्माभिः निर्धारितः, यस्य उपरि तरुणाः प्रवीणाः सर्वे पंडिताः जानीयुः। तेन संस्कृतस्य विकासः सामूहिक वयं प्रेरणां प्राप्स्यामः यत् संस्कृतस्य उत्सर्गीकृत प्राणः एकः व्यक्तिविशेषः भुवनेश्वरकरः कीदृशः आसीत्। अतः तेषाम् आशीर्वादः सर्वेषाम् उपरि पततु। संस्कृतस्य परिबृंहणार्थं संवर्धनार्थं भुवनेश्वरकर महोदयैः यथा प्रयासः कृतः, बहुविधः प्रयासः, ग्रन्थलेखन माध्यमेन, भाषण माध्यमेन, बहूनि पुस्तकानि तेषाम् ओडिशा टेक्स्ट बुक ब्यूरो द्वारा एव प्रकाशितानि सन्ति। अतः पुनः परिवारस्य ये सदस्याः तान् संस्कृते एव प्रवीणान् कृत्वा संस्कृतस्य अपि ते प्रचारं प्रसारं कृतवन्तः। ते अस्माकं सर्वेषाम् आदर्शभूताः। दर्शकाः प्रेरणादायकाः। अतः सम्प्रति पुनरेकवारं सर्वेभ्यः कृतज्ञतां विनिवेद्य, विशेषतः ये तरुणाः अनुसन्धातारः विद्यार्थिनः विद्यन्ते तेभ्यः सर्वेभ्यः शुभाकाङ्क्षाः शुभाशीर्वादं विनिवेद्य अयम् अस्माकं कार्यक्रमः साफल्यमण्डितः नतिततिं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। वयं कृतकृत्याः आचार्याः भवताम् आशीर्वादेन अपि च न सर सुना जाऊ सर
भवन्तः यथा अस्माकं यथा भवन्तः अस्माकं भुवनेश्वर कर महोदयानां विषये अत्र उक्तवन्तः, अस्माकं समये छात्राणां शोधकर्तॄणाम् अपि च मार्गनिर्देशकानां महान् उपकाराय भविष्यति इति हेतोः व्यासश्री परिवार पक्षतः भवतां चरणकमलयोः नतिततिः विनिवेदयामि। भवन्तः जानन्ति अस्माकम् आचार्याः वाग्देवी सरस्वती जेषां कण्ठे स्वयं राजते ते भवन्ति अस्माकम् आचार्याः प्रातस्मरणीयः। अस्माकं समेषां गुरवः साहित्यशास्त्रेषु अलङ्कारशास्त्रेषु कृतभूरिपरिश्रमः प्रमोदचन्द्र मिश्र महोदयाः इदानीं ते औपचारिकरूपेण अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं करिष्यन्ति इति हेतोः आचार्याः अनुरुध्यन्ते अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्तु इति आचार्याः। Oh, प्रमोद सर लेफ्ट ही पुनी प्रमोद सर लेफ्ट ही जंती प्रेस बाइना हां मुझे एक्चुअली के लेफ्ट ही मुझे ठीक है आपने तो बता भी लेफ्ट पर जाओ खाता देखा हां आसीतिले मु देखितिले ना तले प्रथम समय लेफ्ट पर हाँ जगवान आरंभ करन्तु विस्तार अस्ति भल कथा अस्तु तर्हि इदानीं अहम् अनुरुन्धे अस्माकम् अद्यतनीय आचार्यान् जगमोहन आचार्यान् तेषां विषयम् उपस्थापयन्तु। यथा भवन्तः श्रुतवन्तः तेषाम् अद्य आलोच्य विषयः वर्तते भुवनेश्वर करकृतिषु गवेषणाधारा। अयं विषयः अस्माकं समेषां कृते नूतनः वर्तते इति हेतोः अस्माकं गवेषकानां महान् उपकाराय भविष्यति इति हेतोः इदानीम् आचार्याः अनुरुध्यन्ते। भवन्तः प्रारम्भयन्तु आचार्य। नमो नमः। ओम सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। विश्वमशेषमज्ञेयं यथा रीति यथा स्थिति चिरं चालयते यस्तं नमामि चिन्मयं विभुम्। मङ्गलाचरणमिदं भुवनेश्वर करव सर्वाणः मान्याः अस्माकं गुरुपादाः सर्वेषां गुरुपादाः व्यासश्री परिवारस्य मुख्याः प्रोफेसर हरे कृष्ण शतपथी वर्याः अहं महोदयस्य साक्षात् संपर्के अपि अस्ति। अहम् आदौ तावत् आचार्यान् प्रणमामि। अस्माकं गुरुपादाः प्रोफेसर प्रमोद चंद्र मिश्र वर्याः अहं प्रणमामि। आचार्याः व्यासश्री परिवारस्य समन्वयकाः प्रत्येक रविवासरे कार्यक्रमस्य समन्वयं कुर्वन्ति। मान्याः डॉक्टर बुद्धेश्वर षडंगी महोदयाः अग्रजाः कार्यक्रमस्य संयोजकाः अग्रजाः प्रोफेसर प्रशांत कुमार महल महोदयाः उपस्थिताः काव्यरसिकाः सर्वेषां कृते
अहम आदौ तावत् मम प्रणामं विज्ञापयामि। अद्य विषयमस्ति भुवने पंडित भुवनेश्वर कृतिषु गवेषणाधारा। सम्प्रति अर्वाचीन धारा चलति। पंडित भुवनेश्वर कर महोदयः तद्धारायाम् आगच्छति एव। वयं सर्वे जानीमः क्रान्तद्रष्टारः कवयः अलौकिकम् अपौरुषेयं शब्द ब्रह्मं स्वस्य दिव्य दृष्ट्या साहित्य आकारेण भवतु काव्य आकारेण आकृतिं प्रदाय सहृदयेन मनसि दिव्यानन्दस्य अनुभूतिं यच्छन्ति। अतः द्रष्टारः कवयः नूनमेव स्मरणीयाः वन्दनीयाः। आधुनिक भारतवर्षे वयं जानीमः देशे विश्वे वा सन्ति बहवः द्रष्टारः कवयः, तथैव अपि उत्कल प्रदेशे बहवः दिव्य द्रष्टारः कवयः सन्ति जे प्रातस्मरणीय भवन्ति। प्राचीन साहित्यात् आरभ्य अद्यावधि मौलिक रचनायाम् उत्कलस्य स्थानम् उपरि अस्ति। उत्कल प्रदेशस्य स्थानस्य विषये तु वयं जानीमः किमस्ति। उत्कल प्रदेश अंतर्गत नयागढ़ मंडलम नयागढ़ जिल्ला इति अस्ति। नयागढ़ जिल्लायाः नयागढ़ मंडलस्य अपि संस्कृत साहित्यं प्रति अवदानम् अत्यन्तम् उपरि अस्ति। वयं सर्वे जानीमः, सर्वे जानन्ति। नयागढ़ मंडलस्य विद्वांसः सन्ति जे जे प्रान्ते देशे देशान्तरे अपि सुपरिचिताः सुप्रतिष्ठिताः सन्ति सम्प्रति। तर्हि साहित्यम् अलौकिक आनन्दं दिव्यानन्दं दातुं समर्थः भवति। तत् सर्वे वयं जानीमः। तत् किं भवति? चतुर्वर्ग फलप्राप्तेः मार्गं केवलं मात्र साहित्येन एव भविष्यति। तर्हि जानीमः चतुर्वर्ग फलप्राप्ति सुखादल्प अध्ययनेनापि तत्र फलप्राप्ति भवति एव। स्वस्य लेखनी द्वारा उत्तम विश्व चलति। कवेः विश्वचिन्तनं करोति। तो आधुनिक जगति बहवः काव्यकाराः सन्ति। अग्रे किं भविष्यति कथं भविष्यति ते आदौ अपि ज्ञातुं पारयिष्यन्ति। तर्हि सम्प्रति वयं साक्षात् गच्छामः अस्माकं भुवनेश्वर कर शर्माणः। एते कुलीन ब्राह्मण परिवारे जन्मलब्धाः सन्ति। किमस्ति कविः एषः अस्माकम् उत्कल राज्ये नयागढ़ मंडले भुवनेश्वर कर महोदय नयागढ़ मंडल अंतर्गत ओडग्राम इति अस्ति। ओडग्राम ब्लॉक वदति। ओडग्राम निकटवर्ती बाउंसगाडिया इति ग्रामे अस्ति। बाउंसगाडिया इति ग्रामे एकस्मिन् कुलीन ब्राह्मण परिवारे 1925 अब्दे सेप्टेम्बर मासस्य 24 दिनाङ्के आविर्भूत। पिता आसीत्। तर्हि पंडित परिवारे जन्मग्रहणं कृतवान् एषः कर महोदयः। तर्हि तस्य परिवारः यथा अस्माकम् आचार्यः गुरुपादः उक्तं किल, परिवारः संस्कृत परिवारः तथा परिवारः प्राय अधिकं वयं द्रष्टुं न पारयामः। संस्कृत परिवारः तत्र कर महोदयस्य पिता पंडित फकीर कर महोदयः। एषः अपि पंडितः कुलीन पंडितः कौलिक वृत्तिम् अवलम्बनं कृत्वा एते स्वस्य परिवारं परिपोषणं कुर्वन्ति स्म। तर्हि भुवनेश्वर कर महोदयस्य त्रयः पुत्राः तिस्रः दुहितरः। तत्र सर्वेषां प्राथमिक शिक्षा संस्कृतमेव आसीत्। न केवलं प्राथमिक शिक्षा परन्तु मध्यम पुत्र मध्यम कन्या विहाय अपरे सर्वे संस्कृतस्य अध्यापकः अध्यापिका। एतदु वै आनन्दस्य विषयमस्ति। तत्र महोदयस्य पत्नी प्रेम चंद्रमणि देवी सुगृहिणी धर्मपत्नी अस्ति। संपूर्ण परिवारस्य भारम् एषा महोदया नीतवती एव। तर्हि कवेः तत् किञ्चित् सामान्य जे के कुत्र सन्ति कवेः पुत्रः तत्र ज्येष्ठपुत्रः कमललोचनकरः प्रोफेसर कमललोचनकरः सर्वे जानन्ति। संस्कृत प्राध्यापकः अवसरप्राप्तः किन्तु महोदयः उक्तवान्। पुनः मध्यमपुत्रः नारायणकरः किञ्चित्
जंत्री रूपेण कार्यं करोति। कनिष्ठ पुत्रः गंगाधरकरः एषः अपि संस्कृत प्राध्यापकः। न केवलं पुत्रः, वधूः अपि, ज्येष्ठ वधूः कल्पना मिश्रः संस्कृत अध्यापिका। कनिष्ठ वधूः प्रभाती मिश्रः सा अपि संस्कृत अध्यापिका। अनन्तरं कन्या, ज्येष्ठा कन्या प्रोफेसर डॉक्टर कनकलता देवी महोदया सा अपि संस्कृत अध्यापिका। कनिष्ठा कन्या निरुपमा देवी सा अपि संस्कृत अध्यापिका। संपूर्णं परिवारं संस्कृत परिवारम्। एतत्तु अस्माकम् आनन्दस्य विषयः। एकः परिवारः अस्ति, सम्पूर्ण परिवारः संस्कृत परिवारः। अच्छा, कवेः किञ्चित् वैयक्तिक जीवनस्य उपरि आलोकपातं करोमि। आदौ तावत् वदामि, सम्पूर्णं विषय मध्ये भागत्रयेण वदामि। आदौ तावत् किञ्चित् कवेः सामान्य परिचयं, वैयक्तिक परिचयम्, अनन्तरं कवेः साहित्य प्रतिभा, तदनन्तरं गवेषणाधारा। भागत्रयेण वदामि। आदौ तावत् कवेः परिचयं चलति किल। तर्हि अध्ययनं, कविः स्वस्य ग्रामे बाउंसगाडिया इति ग्रामे प्राथमिक शिक्षां समाप्य तत् बाउंसगाडिया निकटवर्ती ओडग्राम इति ग्रामे, ओडग्राम इति मण्डले तत्र टोल अस्ति, रघुनाथ टोल। तत् रघुनाथ टोले तत्र प्रथमा मध्यमा पठितवान्। तदनन्तरं पुरीतः गत्वा एमार मठ, सर्वे जानन्ति पुर्याम् एमार मठ अस्ति किल। एमार मठ अधीनस्थ रघुनाथ टोल मध्ये आचार्यम् उपाधिं प्राप्तवान्। तत्र स्वस्य प्रचेष्टायां कविवरः आंग्ल भाषाम् अपि पुरी मध्ये पठितवान्। न केवलं पारंपरिक दिशा, स अपि आधुनिक दिशा अपि आगतवान्। तत्र पुर्यां श्री कृष्णचंद्र पात्र महोदयस्य साहाय्येन गदाधर उच्च आंग्ल विद्यालयस्य प्रधान आचार्यः, प्रधान शिक्षकः श्री कृष्णचंद्र पात्र महोदयः, एतस्य साहाय्येन तत्र अष्टम श्रेण्याम् अपि प्रविष्टः। तत्र अपि दशम श्रेणीं समुत्तीर्णः। अनन्तरम् अपि सर्वे जानन्ति पूर्वम् आसीत् बीओएल परीक्षायाम् अपि एषः उत्तीर्णः। पुनः उत्कल विश्वविद्यालयस्य अधीने एमए परीक्षायाम् अपि प्रथम श्रेण्याम् उत्तीर्णः एषः। तत्र अध्ययनं तथैव चलति। अध्ययनात् अनन्तरं साक्षादेव कवेः कर्मजीवनं प्रारब्धवान्। तत्र प्रथम आदौ तावत् एत महोदयस्य कर्मजीवनम् आसीत् जाजपुर मण्डलस्य रामबागस्य उच्च माध्यमिक विद्यालये। 1946 वर्षे संस्कृत पंडित रूपेण कार्यं प्रारब्धवान् एषः। अनन्तरं पुरी मंडल अंतर्गत रणपुर बजेन्द्र चंद्रमा माध्यमिक विद्यालये कार्यं कृतवान्। प्रशासनिक दक्षतामपि अस्ति पंडित भुवनेश्वर कर्म शर्माणः। कथमस्ति तत्र 1956 तः 1965 पर्यन्तम् ओडिशा संस्कृत शिक्षा विभागे सहकारी परिदर्शक रूपेण अपि कार्यं कृतवान्। तदनन्तरम् अध्यापक, कुत्र आदौ तावत् सुंदरगढ़ महाविद्यालये संस्कृत अध्यापक रूपेण कार्यं प्रारब्धवान्। अनन्तरं धीरे धीरे संबलपुर महिला महाविद्यालये, गंगाधर मेहर सान्ध्य महाविद्यालये कार्यं कृत्वा तत्र प्राध्यापक पदं लब्धवान्। अनन्तरं 1985 मध्ये प्राध्यापकतः सेवानिवृत्तः एषः। पुनः कवेः किम् अस्ति, कवेः एका रुचि अस्ति। कवि ग्रामीण कवि अस्ति, ग्रामं विहाय अन्यत्र स्थातुम् एते नेच्छन्ति। अतः अवसरात् अनन्तरं स्वस्य ग्रामे आगत्य एषः महोदयस्य निवासः जातम्। ग्रामे स्थित्वा ग्रामतः सर्वत्र परिभ्रमणं कृत्वा कुत्रापि कवि सम्मेलनं भवति, कुत्रापि भाषणं भवति, कुत्रापि किं किं भवति, तत्र ग्रामतः नयगढतः गत्वा तत्सर्वम् एते मान्यः कुर्वन्ति। अतः तत् पूर्वं किञ्चित् अस्माकं गुरुपादः उक्तवान् किल, राष्ट्रपति पुरस्कारेण पुरस्कृतः। न केवलं राष्ट्रपति पुरस्कारेण अपितु बहवः पुरस्काराः एते पुरस्कृतः। बहुविधैः पुरस्कारैः एते मान्यः पुरस्कृतः। विविधेभ्यः अनुष्ठानेभ्यः पुरस्कृतः, संवर्धितः, सम्मानितः एषः कविः। तत्र सुरभारती प्रचार प्रसार क्षेत्रे उल्लेखनीय अवदानम् अस्ति इति कारणतः ओडिशा संस्कृत अकादमी पक्षतः भुवनेश्वरे एते मान्यः संवर्धितः। अनन्तरं
तत्र निखिल उत्कल संस्कृत कवि सम्मेलने कटक नगरे संस्कृत भारती पक्षतः कृष्णानंद संस्कृत सम्मानेन वै एषः सम्मानितः। पुनः भुवनेश्वर संस्कृत परिषद भुवनेश्वरी तत्रापि एषः मान्यः सम्मानितः। पुनः जयदेव सम्मानेन अपि एषः अस्माकं कविवरः सम्मानितः। इतोपि अधिकमस्ति वाचस्पति उपाधिना अपि आचार्याः भुवनेश्वर कर्म शर्माणः सम्मानिताः। केंद्रीय राष्ट्रीय संस्कृत विद्यापीठ संप्रति पूर्वमासीत् राष्ट्रीय संस्कृत विद्यापीठ संप्रति केंद्रीय संस्कृत विश्वविद्यालय तिरुपति इत्यत्र तत्र 2005 and 6 मध्ये तत्र दीक्षान्त समारोहे वाचस्पति इति उपाधिना भूषितः एते मान्याः। पुनः ते राष्ट्रपति सम्मानेन सम्मानितः सन्ति। ग्रामीण कवि ग्रामं विहाय तु अन्यत्र कुत्रापि गन्तुं नेच्छति तर्हि ग्राममेव मूलमस्ति कवेः। तर्हि कविः एतदेव सामान्य वैयक्तिक परिचयम्। अनन्तरं मूलमस्ति कवेः किं कृतिः किम् अस्ति। तत्र कवि स्वस्य प्रतिभा कथं विकसति। कवेः प्रतिभा काव्यद्वारा किम् अस्ति तत्र लेखनी द्वारा। लेखनी विहाय अस्माकं करमान्याः किमपि न चिन्तयति। अग्रे अहं वदामि लेखनी इति नाम्ना एतस्य एका कविता अस्ति। सा कविता बहु आकर्षणीया अस्ति। अग्रे वदामि लेखनी विषये। सम्प्रति साहित्य प्रतिभा विषये वयं चिन्तयामः किं साहित्य प्रतिभा अस्ति। अयं कविः बाल्यादेव प्रतिभा सम्पन्नः आसीत्। पिता पंडितः आसीत् इति कारणतः पितुः इच्छा अपि आसीत् तस्य पुत्रः अपि पंडित भवतु। अतः मेधावी छात्रः अपि आसीत्। ब्राह्मण तथा पंडित परिवारः इति कारणतः संस्कृतं प्रति अपि बाल्यतः अधिकं रुचि आसीत् एतस्य। काव्यादि पठनं बाल्यतः प्रारब्धवान् स्वस्य इच्छया पितुः प्रेरणया अपि। यथा पठनं तथैव धीरे धीरे लघु लघु लेखन कार्यमपि प्रारब्धवान्। क्रमशः काव्य रचनायाः या प्रतिभा अस्ति सा प्रतिभा वयं सर्वे जानीमः। अहं किञ्चित् अग्रे वदामि। महोदयस्य भाषा सरला भाषा अस्ति। कुत्र कुत्र तर्कसंग्रह इत्यादि अस्ति न बालानां सुखबोधाय। तत्र बालानां सुखबोधं कथं भविष्यति तत् चिन्तनं कृत्वा एषः प्रायः सर्वदा सरला सुमधुरा भाषायाः प्रयोगं कुर्वन्ति। पाठकस्य कृते आकर्षणीया भवतु इति विचिन्त्य एषः सर्वदा लघु लघु वाक्यं प्रयोगं कुर्वन्ति। समासबहुलस्य प्रयोगं प्रायतः नास्ति किन्तु छन्द अलङ्कारस्य प्रयोगस्तु अस्ति एव। छन्दसः अलङ्कारस्य प्रयोगं महोदयस्य काव्ये वयं द्रष्टुं पारयामः। तर्हि अग्रे किञ्चित् एतस्य काव्यस्य उपरि चिन्तनं कुर्मः। काव्यधारा किम् अस्ति आदौ एकं काव्यं नीत्वा सामान्यम् आलोचनं करोमि। आदौ तावत् महोदयस्य किम् अस्ति इदानीम् एकं भवति पूतप्रेम काव्यं। पूतप्रेम बहूनि काव्यानि सन्ति। एकम् अहं वदामि। पूतप्रेम 1952 प्रायतः 32 वर्षे 1952 अब्दे विरचितं करो महोदयस्य काव्यमिदं। पंचसर्गात्मकं काव्यं पूतप्रेम। तत्र तुलसीदास संत कवि तुलसीदासस्य जीवनम् अत्र वर्णितं। तत्र प्रथमं काव्यं तर्हि प्रथमं काव्यं दृष्ट्वा वयं कवेः काव्य प्रतिभा कथम अग्रे धीरे धीरे गतिशीलाः भवति तत् ज्ञातुं पारयामः। पूतप्रेम काव्ये नायिका वर्णनायाः एकम् उदाहरणम् अहं वदामि। पूतप्रेम काव्यम् अनुसरणं कृत्वा कवि कथं नायिकायाः वर्णनं करोति एतत् पश्यतु। नायिकायाः वर्णनं कविना करोति किम्। निर्मितानुनियतं च पलाङ्गी कामलुब्धक सुशिक्य जष्टिः नास्य मानस विहंगम पक्षे जेन जत्न शतकैरपि मुक्त। अनन्तरं सुन्दरमस्ति। कर्णभूषणं युतमुखमस्य सर्वदास्य पुरतः समानुर्त्यत्
स्तास्नु पार्श्व चपला जुक्त जुक्ता ई पूर्व इंदुरीव मानसहारी तत्र तथा एव का भवति महोदयस। अनन्तरं काव्य अपि प्रकृति वर्णना अत्र अस्मिन्नेव काव्ये पूतप्रेम काव्ये प्रकृति वर्णना कथं भवति वयं जानीमः अग्रे वदामि न प्रकृति वर्णना आधुनिक कवयः प्रकृति वर्णना कथं कुर्वन्ति नायिका वर्णना कथं कुर्वन्ति तदुपरि अपि छात्राः गवेषणां कर्तुं पारयन्ति। प्रकृति उपरि वदामि उदाहरणम् एकं किमस्ति तत्र दिवाकरस्य अनन्तरं नभमण्डले धरणि वक्षसि कृष्ण वस्त्र परिहितायाः निशायाः शनैः शनैः आगमन वेलायां धरण्याः शोभा कीदृशीमासीत् तत् उदाहरणम् एकम्। वरुणादिं मुख चुम्बन लालसो वियति रक्त तनुस्तरणीस्तदा कश्चैर्बहुधा परिरम्भणं रचयितुं समसेवन वारुणीं तथा एव कवेः एकं प्रथमं काव्यं किञ्चित् सामान्य वदामि। अनन्तरं द्वितीयमस्ति अनुदीत काव्यम् अनुदीत पुस्तकं काव्यं तद् न आचार्यः उक्तवान् किल अस्माकं भुवनेश्वर राज्य पुस्तक राज्य प्रकाशन संस्था प्रकाशितम् ए.बी. किथ् महोदयस्य ए हिस्ट्री ऑफ संस्कृत लिटरेचर इति पुस्तकस्य अनुवादम् तत् अनुवादं पुस्तकम् अनन्तरं 1987 मध्ये प्रकाशितम् एतस्य महोदयस्य तत्र यथा ए.बी. किथ् महोदयः लिखितवान् तस्य सम्यक् अनुवादम् अत्र वयं द्रष्टुं पारयामः। अनुदीत पुस्तकम् एतदपि अस्ति। अनन्तरं कवे अनन्तरम् आगच्छति दोषशतकम् अपरम् एकं काव्यम् अस्ति। अनन्तरं दोषशतकं काव्यं 1993 मध्ये रचितम्। अत्र किमस्ति देशस्य जा दुरावस्था वयमपि द्रष्टुं पारयामः तदानीन्तन समये अपि कविवरः दृष्टवान् देशस्य जा दुरावस्था अस्ति नैतिक दुरावस्थाम् अधिकृत्य काव्यमिदं लिखितमिति स्वयं कविः स्वस्य प्रस्तावनायां वदति। मानवीय गुणाः क्षीणाः भवति मूल्यबोधस्य वर्धनाय काव्यमिदं पठनीयम् इति तर्हि तत्र किम् अत्र भवति तर्हि देशस्य जा स्थितिः अस्ति नैतिक अवस्था अतीव शोचनीया मानवीय गुणाः क्षीणोऽपि जाता हृदयात् दया परोपकारः परिक्षीणः न कश्चित् विश्वासं करोति कस्मिन्नपि विश्वासं न करोति सर्वथा एव सन्देहस्य भावः मनसि सन्देहो भावः सदैव विराजते स्वार्थं विहाय कोऽपि किमपि कार्यं कर्तुमपि नेच्छति कि अनन्तरं किं भवति एतस्मिन् विषयम् आधारीकृत्य कविः अपि एकं पद्यं लिखति पद्यं पठामि शृण्वन्तु सरल भाषायाम् अस्ति साक्षात् संस्कृत पद्यं पठामः चेदपि वयं ज्ञातुं पारयामः कविः कथं सरल भाषया लिखति करियति काव्यं पद्यं किमस्ति दुर्नीतिरुन्नति पदं परितः प्रयाति साधु समुन्नति गुणो नतिनेति नित्यं मुकायते गुणिजनः खलराजनीतौ हे काल पश्य तव चित्रगतेः प्रभावम् मिथ्या प्रवञ्चन पटु खलित स्वभावः वाचाट चाटु वचनैर्बहवो विमुग्धा सर्वत्र साधु चरितश्चरतीह मौनम् देशस्य सम्प्रति दशा सुदस्यैश्च चूतैः यत् साधु कर्म भवतीह च राजकीयम् तत् कर्म साधन धनात् क्व कियन्ति यान्ति को वा वदेत् किमपि पा शृणुयात् च को वा गृहणात्यपोहि विटपि चरणैरदृशैः सम्प्रति समस्या वक्तुं कुत्रापि वयं गन्तुं न पारयामः कोऽपि न शृण्वति तदानीन्तने कविः तथा विलिखति तत्र दोषशतकं काव्ये कवेः चिन्तनं तथैव अस्ति। दोषशतकम् अनन्तरं
अपरम एकमस्ति यथा अनुवादमासीत् तथैव टीका अपि अस्ति महोदयस्य। टीका किमस्ति? सूर्यशतकस्य उपरि टीका अपि अस्ति। तत्र मयूरकवेः सूर्यशतकम् अस्ति, सूर्यशतकस्य टीका अपि एते विरचिता। मयूरशतकं मन्दाक्रान्ता श्रगधर प्रायतः श्रगधर छन्दसा अस्ति मयूरशतकं। सूर्यशतकस्य टीका अपि एते सुन्दरतया सरल भाषया। सूर्यशतकं कठिनम् अस्ति, परन्तु कर महोदयस्य टीका सरला सुमधुरा अपि अस्ति। अनन्तरं काव्यम् अस्ति जीवन दर्शनम्। दोषशतकं सामाजिकी कवि अस्ति। कवेः प्राचीनाः जे सन्ति अस्माकं कवयः तेषामपि अनुसरणं कृत्वा लिखन्ति, पुनः सामाजिक तत्त्वाधारेण अपि लिखन्ति। समाजस्य चित्रं दृष्ट्वा अपि एते काव्यानि विरचितानि। अनन्तरम् एकं काव्यम् आलोचयामः जीवन दर्शनम्। जीवन दर्शनं कवेः अपराकृति अस्ति। 1997 तमे वर्षे प्रकाशितं जीवन दर्शनम्। आदौ तावत् लोकभाषा प्रचार समितितः प्रकाशितः, अनन्तरं चौखम्बा संस्कृत संस्था द्वारा प्रकाशितमस्ति जीवन दर्शनम्। स्वस्य परिचयं प्रदाय काव्ये कविः गुरु पंडित काशीनाथ मिश्र शर्मणः स्मृतिचारणं कुर्वन्ति अत्र अस्मिन् काव्ये। अत्र अपि किञ्चित् पारम्परिक धारायाः अनुसरणं भवति। तत्र पंचदेवता स्तुतिः कवि कथं करोति? उदाहरणं गणेशो भास्करो विष्णुः शिव दुर्गा तथैव च भिन्नं भिन्नं न कर्तव्यं पंचदेव नमस्तुते। वयं शृण्मः, पूर्वं वयं श्रुतवन्तः किल, तथैव किञ्चित् अत्र अस्ति पंचदेवता स्तुति तथा एव अस्ति। अत्र प्रायतः स्तुतियुक्ताः पद्यानि बहवः तत्र, पुनः अत्र शास्त्राणाम् अनुकरणेन अपि पद्यानि वर्तन्ते। शास्त्राणाम् अनुकरणेन बहूनि पद्यानि वयम् अत्र द्रष्टुं पारयामः जीवन दर्शनम् इति काव्यग्रन्थे। किम् एकम् अस्ति, वयं सर्वे जानीमः, तत्र क्षमा अपराध स्तोत्रमस्ति, देव्याः अस्ति। तत्र कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। तदनु रूपं कवि लिखति कि क्षमा याचनां कथम् उपस्थापयति मातुः सविधे। वदामि किल, सुतो शिष्टाचारः स्वविषयपरः कुत्सित सखो यथेच्छाधारी वा भवतु जननै पृच्छतु न वा सदा श्रेयो दीपः ज्वलयति पुत्राय जननी कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। सर्वदा माता श्रेयो दीप जननी एव पुत्राय, परन्तु कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। शंकराचार्यस्य आदि शंकराचार्यस्य अनुसरणं कृत्वा एते मान्याः तथा एव लिखन्ति। तत्र पुनः किमस्ति, नीतिशिक्षा विषयं नीत्वा अत्र पद्य तत्र जीवन दर्शने नीतिशिक्षा विषयं नीत्वा अपि सन्ति। किं नीतिशिक्षा अस्ति? तत्र लघु लघु बालाः कथं जीवनयापनं कुर्वन्ति, बालानां जीवनं कथं भवितव्यं, जुवानः कथं भवितव्यं, वृद्धावस्थायां कथं भवितव्यम्, एकम् एकं विषयं नीत्वा बहूनि पद्यानि अस्मिन् जीवन दर्शन इति काव्यग्रन्थे अस्ति एव। तत्र एकम् अहं वदामि, एकं काव्यं पठामि। तत्र किमस्ति, बालचरितमिति पद्यमस्ति। तत्र किमस्ति, यथा संबाल्येऽहं सहचरैः क्रीडितुमना, यथा संबाल्येऽहं सहचरैः क्रीडितुमना, तथा नासं पाठ्ये नियता विषये दत्त हृदयः, समं संख्याहास क्वचिदपि स भास क्वकलः, कदा खलो मेलो मम सकल आसीत् प्रियतरः। बाल्य अवस्थायां यथा भवति तस्मिन् विषये। अपरं बाल्य चापलता हेतोः आत्मनः अज्ञता प्रकटनं कथं देव्याः भगवतः पार्श्वे करोति, अज्ञता प्रकटनं काव्यम् अस्ति अपि
शिशुत्वे चापल्यं भुवि भवति सर्वस्व सहजम् तदा तद बाल्यानां मतिर परिपक्वा मृदुतरा कथं भक्ति वामे वयसि प्रथमे स्वात्वयि शिवे तदर्थं नो दूये त्वमसि हि विधात्री चलमते। तथा जीवन दर्शनम कवितायां कवेः तथैव चिन्तनमस्ति दर्शनम तथैव चलति जीवन दर्शनम इति काव्ये। अनन्तरं अपरम् एकं काव्यम् अनन्तरं भवति चयनम्। चयनमस्ति कवेः अपराकृति 2004 मध्ये 2004 अब्दे प्रकाशितं चयनं किमस्ति अत्र भिन्नं भिन्नं स्थितिं विचार्य कतिपयाः श्लोका विरचिताः। अत्र प्रसादगुणः विराजते। सामाजिक स्थितिं कथं वर्तते तस्मिन् विषये काव्यग्रन्थे यत्र तत्र प्रायतः वर्णितमस्ति चयन इति ग्रन्थे। तत्र कवेः कृते लेखनी सर्वदा एव आवश्यक। एतत् चयन मध्ये लेखनी इति नाम्ना एकं काव्यम् अस्ति। लेखनी मध्ये कवि स्वस्य चिन्तनं कथं प्रकाशं करोति तदेव अत्यन्तम् आनन्ददायकम् अस्ति। किमस्ति कवेः कृते लेखनी सर्वदा एव आवश्यक। लेखनी विहाय कवेः अन्यत्र किमपि आवश्यकं नास्ति इति कवि चिन्तयति। एकदा किं जातं कवेः हस्तात् लेखनी असावधानवशतः पतिता लेखनीम् उद्दिश्य साक्षात् झटिति एव कवि काव्यं निर्झरिणीं चालयति लेखनी इति कविता शीर्षकेन। अत्र लेखनी इति कविता शीर्षकं परन्तु तत्रापि सामाजिक अवस्था कथं वर्तते तत् विषये अपि वयं चिन्तयामः। प्रथमम् एकं पद्यम् अहं पठामि लेखनी विषय कथं कवि किं चिन्तयति। हे लेखनी त्वमसि मे चिरमन्नदात्री। लेखनी अर्णदात्री एव। हे लेखनी त्वमसि मे चिरमन्नदात्री किंग्रो सतो मम सयात् खलितागतासि माया हि मे करतलात् प्रणमामि तावत् आशिस्तवास्तु सततं मयि सेवकते। हस्ततः लेखनी पतितः अनन्तरं कवेः काव्यम् हे लेखनी त्वमसि मे चिरमन्नदात्री। अतः लेखनी कवितायां तथा एव आगच्छति। अनन्तरं चयन कवितायाम् अस्मिन् ग्रन्थे प्रायतः चयन काव्यग्रन्थे उत्कलीय छन्दसः अपि प्रयोगं वयं द्रष्टुं पारयामः। बहूनि पद्यानि सन्ति। समस्यापूर्ति संस्कृत पंडितानाम् एका रुचिः अस्ति समस्यापूर्ति। अत्र अस्मिन् ग्रन्थे समस्यापूर्ति अपि वर्तते। रामायणं मर्यादा पुरुषोत्तम भगवान् श्री रामचन्द्रस्य आगमनं जातं तु वयं सर्वे जानीमः। वयं सर्वे आनन्दिताः। पुनः रामायणस्य विषयं नीत्वा बहूनि पद्यानि अस्मिन् चयनम् इति काव्यग्रन्थे वयं द्रष्टुं पारयामः। रामायण माहात्म्यं पद्येषु कवेः श्री रामस्य भक्ति बहु शोभनीया अस्ति, आकर्षणीया अपि अस्ति। पुनः सीतायाः बन्धनं यत् अस्ति किल तदेव तत्रापि करुणरसस्य बाहुल्यं वर्तते। सीताबन्धनं मध्ये करुणरसस्य बाहुल्यं वयं द्रष्टुं पारयामः। पुनः धनुर्भंग कवितायां धनुर्भंग नाम्ना अपि अस्मिन् काव्यग्रन्थे एका कविता वर्तते। तत्रापि व्याकरण प्रयोगं वयं द्रष्टुं पारयामः। यत्र वयं जानीमः भट्टी काव्ये व्याकरण ग्रन्थं भट्टी काव्यमस्ति। अत्र निरन्त धातूनां व्यवहारे कवेः व्याकरण वैदुष्यं बहु रुचिकरम् अस्ति। धनुर्भंग इति कवितायां कवेः तत्र अत्र एकं सुन्दर अलङ्करणम् अस्ति। उपमा अलङ्करणं लेखनीं नीत्वा कथं सुन्दरम् अलङ्करणं भवति एकम् उदाहरणं ददामि। अनन्तरं प्रायतः समापयामि। किमस्ति उदाहरणं पठामि अनन्तरं तस्य किञ्चित् आलोचना करोमि। अस्माकं समालोचकाः आलोचितवन्तः स्निग्धावगुण्ठनवती
तरुणीव मुग्धा संसादितात्मवदना प्रतिभाति मे त्वं जस्या अनावृत मुखादमुतायमाना धारा तदास्यत इव स्फुरति प्रकाशम। लेखन्याः उपरि अस्ति किल तद् यथा बहिर्गच्छति तथैव अवकुण्ठनवती नायिका किम् अस्ति अत्र उपम अलङ्कारः योजयित्वा आवृतमुखी लेखनी अवगुण्ठनेन आवृतमुखी तरुणी इव भाति इति कवि वर्णयति। यथा स्निग्धा अवगुण्ठनवती मुग्धा तरुणी विभाति तथा आवृतमुखी लेखनी अपि भाति। यथा तरुणी नायकस्य सन्मुखे अनावृतमुखी सती अर्थात अवगुण्ठनं मोचयित्वा नायकस्य पुरस्तात् स्मितमुखं दर्शयति मधुगिरा तन मनोहरति तथा एव लेखनी अपि कवेः पुरस्तात् अनावृतमुखीं सती नवरस रुचिरं काव्यं प्रकाशं कृत्वा कवेः तन मनोहरति कवेः मनोहरति। यथा नायिका तथा लेखनी तत्र चयन मध्ये सुंदर लेखनी इति पद्ये कविना तथा एव दर्शयति। अनन्तरं लेखनी चयनात् अनन्तरं एक किमस्ति अपरम् एकं काव्यम् अस्ति शेषस्वनीतम्। शेषस्वनीतं काव्यग्रन्थम् अस्ति तत्र लघुकाव्यम् अस्ति। तत्र शेषस्वनीतं लघुकाव्य शास्त्रीयधाराम् आलोच्यते। तत्र शास्त्रीयधारां काव्यस्य प्रारम्भे श्री वेंकटेश स्तुति अस्ति, अन्तिमे श्री नरसिंह स्तुति अछि। कथमस्ति तत्र कविः स्वयं वदति तत्र वाचस्पति उपाधिना कविः किल भूषितः तिरुपतितः। तर्हि 2007 मध्ये यदा एषः महोदयः तिरुपतिं गच्छति तत् पूर्वं कटके वेंकटेश स्तुतिं लिखति इति स्वयं वदति। कथमस्ति स्तुति? पूरयन्त विरत भुवि भक्तवाञ्छा पूरयत्य विरतं भुवि भक्तवाञ्छा यः दीन दुःखी दलिता नयति स्वमङ्गम् आनन्दयत्यनुदितं विपदा विसन्नः तं वेङ्कटेशमनिशं शरणं प्रपद्ये। वेङ्कटेश स्तुति अस्ति। अत्र वयं द्रष्टुं पारयामः शेषस्वनीतं काव्यग्रन्थे भिन्नं भिन्नं शीर्षकम् अस्ति। आदौ किम् अस्ति मुख्यं चतुर्विधं शीर्षकम् अस्ति। अत्र प्रथमम् अस्ति जयतु मूर्तिमिति सूरभारती। जयतु मूर्तिमिति सूरभारती इति शीर्षकेन कविः किं लिखति? सूरभारत्याः संस्कृतभाषायाः प्रशंसा करोति। संस्कृतभाषायाः प्रशंसाम् आधारीकृत्य बहूनि पद्यानि अस्मिन् शीर्षकेन लिखितः एष कविना। अनन्तरं द्वितीयं शीर्षकम् अस्ति सूर्यार्घम्। सूर्यस्य भगवतः सूर्यस्य उद्देश्येन बहूनि पद्यानि अत्र प्रायतः 21 पद्यानि अत्र अस्ति। सूर्यार्घम् इति शीर्षकेन 21 पद्यानि सन्ति। तत्र सूर्यस्य विषयेन लिखितं पूर्वम् अस्ति सूर्यशतकस्य उपरि अपि टीका कृता। सम्प्रति द्वितीयं शीर्षकम् तृतीयं शीर्षकमस्ति काकः। काकस्य विषये कवि किं वदति पश्यतु। कवेः चिन्तनमस्ति काकस्य रटनं न विनोदकम्। कोऽपि न इच्छति काकस्य रटनं, किन्तु काकस्य रटनं किं करोति? काकस्य रटनं शयनरतान् जनान् एव प्रतिदिनं चेतयति। जे शयनरताः सन्ति आलस्य जनाः सन्ति, आलस्य जनानां चेतनां प्रदानं करोति काकः। तर्हि तथैव पुनः अन्य कोऽपि खगः एतत् कर्मं कर्तुं किं पारयति वा? कवि प्रश्नं करोति। यथा काकः कर्तुं पारयति जनान् चेतना प्रदानं कर्तुं पारयति तथा अन्य कोऽपि खगाः वा कर्तुं पारयन्ति वा? तत् कवेः प्रश्नमस्ति। तर्हि एतदेव किञ्चित् शिक्षामूलकानि पद्यानि अत्र वर्तन्ते। प्रायतः अत्र 11 श्लोकः अस्ति अत्र काकः इति शीर्षकेन। अनन्तरम् अस्ति भातृभक्तिः। तत्र भगवतः श्री मर्यादा पुरुषोत्तम भगवान् श्री रामस्य सेवकः इति अहं जानामि। किमर्थं जानामि? ओडग्रामे रघुनाथ देवस्य मन्दिरम् अस्ति, यत्र
उत्कल प्रदेशस्य महाकवि उपेन्द्र भञ्जः तत्र एव ज्ञान प्राप्तिं कृतवान् रघुनाथ मन्दिरस्य पार्श्वे उपविश्य। तत् गल्पमस्ति। तत्र उपेन्द्र भञ्जस्य ज्ञान भूमि अस्ति ओडग्राम रघुनाथ मन्दिरम्। रघुनाथ मन्दिरस्य पार्श्वे एतस्य महोदयस्य गृहं बांश गाडिया प्रायतः 3 वा 5 किलोमीटरं भविष्यति इति मन्ये। रघु भगवतः श्रीरामस्य सेवकः एषः अस्ति। तत्र काव्यग्रन्थतः वयं द्रष्टुं पारयामः। अनन्तरम् अस्ति भातृभक्ति। भातृभक्ति इति काव्यग्रन्थे भगवतः श्रीरामस्य जीवने कथं भातृभक्ति आसीत्, भरतस्य कथम् आसीत् वा तत् सर्वं सुन्दरतया लिखति अस्मिन् काव्यग्रन्थे एषः महोदय। अनन्तरम् एकं काव्यग्रन्थम् अस्ति उपदेश द्विशती। उपदेश द्विशती प्रायतः महोदयस्य अन्तिमा कृति, परन्तु अत्यन्तं सहजम्, अनुष्टुप् छन्दसा एव, अत्यन्तं सरलं विषयमपि अत्यन्तं हृदयकर्षी, अत्यन्तं आकर्षणीयं चिन्तनीयं विषयम् उपदेश द्विशती इति काव्यम्। तत्र कवि स्वयं लिखति उपदेश द्विशती इति काव्यग्रन्थे, काव्यं सम्प्रति अस्ति इति मम सविधे, उपदेश तथा आशय प्रकटनं करोति कवि। किं लिखति? गंगाधर मेहर महाविद्यालयात् अवसर प्राप्तः, तत् अवसर प्राप्तेः परं स्वजन्म स्थान प्रीतिः मे तत् ग्रामस्य पूर्वा पवित्रता सरल जीवन यात्रा सरसा प्राकृतिश्च उपनियन्ते द्रुततरम् अपचयः केवलः बहिर्भाग्य वस्तुषु लोकचरित्रमनुदितं खीयते तराम ततो मे उपदेश द्विशती लेखनी प्रवृत्ति अद्यतः। तत्र ग्रामे उपविश्य ग्रामस्य परिवेशं दृष्ट्वा ग्राम्य परिवेश कथं धीरे धीरे पतनोतः पतनं परिगच्छति तद् विचिन्त्य दुःखेन उपदेश द्विशती काव्यग्रन्थं लिखति। अत्र उपदेश द्विशती इति काव्ये 5,200 श्लोकाः सन्ति। वैशिष्ट्यं काव्यस्य विशेष वैशिष्ट्यमस्ति अत्यन्तं सरलं सुमधुरम्। एकं काव्यं पठामि, पठने एव तस्य बोधः आविष्यति। किमस्ति काव्यं कृतमस्ति? निस्वार्थो नीतिवान् ज्ञानी दया सेवा परो नरः कर्मानुसारमेत्येव पुण्यं मोक्ष परं ध्रुवम्। अपरं काव्यमस्ति पितुः प्रदेशः पार्वत्या देवभूमि हिमालयः उच्चैः पुण्यवतां धामं स्वर्णदीप स्वर्णादि जन्मभूश्रुतः। एतद् पुनः किमस्ति? अनन्तरम् अस्माकम् अत्र दूषयोत्या किमस्ति? जनानां ग्रामे ग्रामे परिवेश दूषितः भवति किल? प्रायतः ग्राम्य परिवेश दूषितः किमपि कारणं भवतु अत्रापि अस्ति। राजनीतिकारणतः ग्राम्य परिवेश दूषितः। कविना मध्ये मध्ये अत्र कुत्रापि सामाजिक परिवेशं नीत्वा लिखति। यत्र तत्र ग्राम्य परिवेश दूषित केवलम् एकमेव कारणं ग्राम्य परिवेशस्य तद् राजनीति भवति, भातृकलह अपि भवति। भातृकलहतः एवं राजनीति कारणतः ग्राम्य परिवेश दूषितः। कवि किं लिखति? दूषयित्वा मति हिंसा उपथं प्रापयत्यलम् विचार्य बुद्धिमान् हिंसा शत्रुबन्धुयत् ध्रुवः। तथा एव जीवन दर्शनस्य अनन्तरम् अस्माकम् उपदेश द्विशती काव्यग्रन्थे कविः अत्यन्त आनन्देन लिखति। अद्य प्रथमं तावत् उपदेश द्विशती इति काव्यस्य मङ्गलाचरणं पठितवान्। अनन्तरम् अस्मिन् काव्यग्रन्थे समन्वयस्य बोधकः भवति कविः। अन्तिम समये अहं पश्यामि कविः समन्वयस्य बोधकः भवति। सर्वधर्म समन्वयस्य चिन्तनमपि कवेः मनसि आयाति। अनन्तरं परिशिष्टे कवि किं लिखति? जगन्नाथस्तु बुद्धोस्तु जिशुर्वास्तान् महमदः न परस्परयोः भिन्ना विद्धितानेकमीश्वरम् एको अहं बहुश्यामः तदपि चिन्तनम् अत्र अस्ति। अनन्तरम् अप्रकाशितम् एकम् अस्ति त्रिरङ्गम् अस्माकं त्रिरङ्गं तद् वयं ज्ञातुं पारयामः। अस्माकं भारतस्य आधारः त्रिरङ्गम् अस्ति। तत्रापि
अप्रकाशितम् अस्ति इतोपि काव्यद्वयम् अस्ति किमस्ति तत् भारत भूप्रशस्ति तत् भारतस्य वर्णना अत्र अस्ति अनन्तरमस्ति मानस हंसदूतम् भारत भूप्रशस्ति त्रिरङ्गम् इतोपि काव्यत्रयस्य विषये किमपि लेखनं सम्प्रति नास्ति तर्हि एतदेव कविः वाचस्पति उपाधिना भूषितः मान्यः भुवनेश्वर कर्म शर्माणः कृति तर्हि अस्माकं की गवेषणाधारा कथम् आगमिष्यति गवेषणाधारा तु अस्ति एव वयम् इतः किं किं कर्तुं पारयामः गवेषणजाता तिरुपतितः उत्कल विश्वविद्यालयतः जगन्नाथ विश्वविद्यालयतः महोदयस्य काव्यग्रन्थं नीत्वा गवेषणा सञ्जाता इतोपि बहूनि प्रबन्धानि अपि तत्र पत्रवाचकरण समये पठितवन्तः बहवः विद्वांसः अत्र तत्र प्रायतः तर्हि इतोपि अत्र वयं गवेषणा कर्तुं किं किं पारयामः गवेषणायाः धारा कुत्र कुत्र अस्ति अत्र काव्यसौन्दर्यं वयं काव्यसौन्दर्यं द्रष्टुं पारयामः नायिकायाः एका उदाहरणम् उक्तं किल तथा एव प्रकृतेः उदाहरणम् अपि नायिकायाः तत् काव्यसौन्दर्यम् अस्ति आधुनिकः कविः 1925 अब्दे जन्मम् अस्ति तर्हि 20 शतकस्य कविः एकविंशति शतकस्य कविः कथं काव्यसौन्दर्यं पश्यति तदपि अनन्तरं जीवनरहस्यं सम्प्रति आधुनिके समये जीवनरहस्यम् एकं विषयं गुरुत्वपूर्ण विषयम् अस्ति वयम् इतोपि वयं द्रष्टुं पारयामः तत्र सब थीम् मध्ये आगमिष्यति दुर्नीतिः दुराचारः तद् अस्ति समाजस्य कलुषित अवस्था अस्ति कलुषित अवस्थायाः दूराकरणार्थं वयं किं कुर्मः तद् व्यङ्ग्याकारेण कटाक्षेण अपि बहूनि पद्यानि वयं द्रष्टुं पारयामः महोदयस्य काव्यग्रन्थे रसः अपि वयं द्रष्टुं रसः अस्ति नूतन सम्प्रति विक्षोभरसः देशभक्तिरसः तथा एव अस्माकं यशरास दशभूषणम् एकं काव्य अस्माकं किं यशरास दशभूषणं नाम मने किम् एकमस्ति आधुनिक अलङ्कार ग्रन्थः अस्ति विस्मृतवान् सम्प्रति तत्र दुर्नीति रसः अस्ति देशभक्ति रसः अपि अस्ति तद्विषये अपि अस्माकं रसस्य चिन्तनं तु अस्ति एव नवरसः तत् चलति अनन्तरं नूतनाः के रसाः सन्ति तदुपरि वयं चिन्तनं कर्तुं पारयामः अनन्तरं दार्शनिकचिन्तनं दर्शनस्य दृष्टिः कथम् अस्ति आधुनिक कविः कथं चिन्तयति तस्य दृष्टिः कथम् अस्ति तदपि वयं दर्शनस्य चिन्तनं कर्तुं पारयामः प्रकृतिवर्णना तत् तु अस्ति एव प्रदूषणं शिल्पकला कला अस्ति शिल्पकला वस्तुकला मानवीयकलायाः चित्रणमपि वयम् अत्र द्रष्टुं पारयामः ग्राम्यजीवनस्य सुन्दर परिवेषणं कविना यत्र तत्र स्वस्य काव्यग्रन्थे कुत्रापि आलोचयति तर्हि ग्राम्य परिवेशस्य सुन्दरं चित्रणं वयं कर्तुं पारयामः तत्र देशभक्ति सम्प्रति विशेषमेव आवश्यकम् अस्ति देशभक्ति तत्र भारत भूप्रशस्ति अस्ति त्रिरङ्गम् अस्ति पुनः अन्यस्मिन् काव्ये जीवनदर्शनमस्ति चयनम् अस्ति तत्र प्राय प्रत्येकस्मिन् काव्ये देशभक्ति अपि वयं द्रष्टुं पारयामः अनन्तरं सर्वे गवेषकाः अत्र सन्ति आचार्याः सन्ति सम्प्रति न्यू एजुकेशन पॉलिसी मध्ये मूल्यबोध एथिक्स उपरि अधिकं चिन्तनं भवति तत्र एथिक्स कुत्र अस्ति मूल्यबोध अस्ति कुत्र तदुपरि चिन्तनं कुर्मः मानवीय मूल्यबोध नैतिक मूल्यबोध व्यावहारिक मूल्यबोध तत्र मूल्यबोधस्य एथिक्स उपरि अपि चिन्तनं भवितुम् अर्हति अस्मिन् काले अनन्तरं किं कर्तुं पारयामः तुलनात्मकम् अध्ययनम् इतः अपि वयं तुलनात्मकम् अध्ययनम् अपि कर्तुं पारयामः कुत्र प्राचीनैः जे कवयः सन्ति तेन कथं तुलना भवति आधुनिकैः अर्वाचीनैः जे कविभिः सह तुलना भविष्यति प्राचीनैः अपि कविभिः सह तुलना भविष्यति तुलनात्मकम् अध्ययनमपि कर्तुं पारयामः तर्हि गवेषणाधारा महोदयस्य काव्यकृतौ अधिकमेव अस्ति इतोपि अग्रे गत्वा वयम् अधिकं चिन्तनं कुर्मः गवेषणाधारायाः या प्रक्रिया भवति प्रक्रियायां गच्छामः नूतना इतोपि आविष्करणं कर्तुं वयं पारयामः समापयामि जयतु भारतं जयतु संस्कृतम् धन्यवादाः आचार्याः भवद्भिः बहु सुन्दरं
उपस्थापितम् अद्य पंडित भुवनेश्वर कर कृतिषु गवेषणाधारा इति अस्मिन् इति विषयम् आधारीकृत्य भवन्तः अस्माकं समीपे सम्यक् उपस्थापितवन्तः। अस्मिन् प्रसंगे तत्र भुवनेश्वर कर महोदयानां जन्म उत्कल प्रदेशे नयागढ़ मंडले ब्राह्मण परिवारे तस्य जन्म ओडोग्राम समीपवर्ती बाउंसगाडिया इति ग्रामे तस्य जन्म 1925 सेप्टेम्बर मासस्य 24 तारिकायाम् इति भवन्तः उक्तवन्तः। तत्र तस्य पिता फकीर करः पुनश्च तत्र कवेः त्रयो पुत्राः कन्याद्वयम् इति भवन्तः उक्तवन्तः। कन्यात्रयम् पुत्रोऽपि त्रयम्। अस्तु, अच्छा, तर्हि अत्र सर्वे केवलं मध्यमपुत्रं मध्यमां कन्यां विहाय सर्वे ते संस्कृतज्ञाः। ते कुत्र संस्कृतम् आधारीकृत्य वृत्तिमपि कुर्वन्ति। तत्र नारायणकरः, गंगाधरकरः, कल्पना मिश्र, प्रभाती मिश्र, पुनश्च कनकलता, निरुपमा देवी एताः सर्वाः एते सर्वे तस्य सन्ततयः भवन्ति। अस्मिन् विषये भवन्तः सम्यक् उक्तवन्तः। कवेः अध्ययनं कुतः अभवत्? तत्र बांसगाडिया इति ग्रामे प्राथमिक शिक्षां समाप्य तत्र ओडोग्रामे ते प्रथमां मध्यमाम् उपाधिं प्राप्तवन्तः। पुनश्च पुरीं प्रति ते आगत्य MR मठे आचार्य उपाधिं प्राप्तवन्तः। उत्कल विश्वविद्यालयात् प्रथमश्रेण्याम् अपि उत्तीर्णः अयं कविः। तत्र जाजपुर तत्रापि स वृत्तिं कृतवान् 1946 मध्ये। पुनश्च 1956 तः 1965 ओडिशा संस्कृत परिषदः परिदर्शकः आसीत् अयं कविः। 1985 तः 1985 मध्ये अयं कविः सेवानिवृत्तः अभवत्। तत्र ओडिशा बहुभिः सम्मानैः इमे सम्मानिताः। तत्र कृष्णानंद सम्मानेन सम्मानितः, जयदेव सम्मानेन सम्मानितः अयं कविः। वाचस्पति उपाधिना 2005 तः 2006 मध्ये केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः जयदेव सम्मानेन वाचस्पति उपाधिना इमे भूषिताः अभवन्। अस्मिन् विषये भवन्तः सम्यक् उक्तवन्तः। पुनश्च कवेः कृति, कवेः याः कृतयः सन्ति तस्मिन् विषये भवन्तः आलोचितवन्तः। तासु कृतिषु पुष्पपूत प्रेम काव्यं 1952 वर्षे काव्यमिदं प्रकाशितम् अभवत्। अत्र 5 सर्गाः विलसन्ति। तुलसीदासस्य जीवनम् आधारीकृत्य विरचितमस्ति इदं काव्यम्। अत्र नायिका वर्णनं, प्रकृति वर्णनं सम्यक् रूपेण सुचारुरूपेण प्राप्यते, भवन्तः उक्तवन्तः उदाहरणमाध्यमेन। पुनश्च अनुदित काव्येषु हिस्ट्री ऑफ संस्कृत लिटरेचर बाय एबी कीथ एतेषाम् एबी कीथ महोदयानां संस्कृत शास्त्रस्य संस्कृत साहित्य इतिहासस्य अनुवादम् इमे कृतवन्तः। पुनश्च दोषशतकं 1993 मध्ये तत्र विरचितमस्ति इदं काव्यं। देशस्य दुरवस्थाम् आधारीकृत्य, नैतिक दुरवस्थाम् आधारीकृत्य विरचितमस्ति इदं काव्यं। देशस्य या स्थिति ताम् आधारीकृत्य कविः रचितवान् इदं काव्यं। पुनश्च टीका ग्रन्थः इमे रचितवन्तः। सूर्यशतकस्य उपरि विरचिता वर्तते टीका श्रद्धरा छन्दसा। पुनश्च जीवन दर्शनम् इति एकं काव्यं वर्तते। तत्र 1997 वर्षे प्रकाशितमस्ति। अत्र यथा शंकराचार्येण विरचितं कुपुत्र जायेत क्वचिदपि कुमाता न भवति, तथैव अयं कविः तत्र निर्जासं नीत्वा अयं कविः अपि रचयति कुपुत्र जायेत क्वचिदपि कुमाता न भवति। अनन्तरम् आगच्छति चयनं। 2004 मध्ये प्रकाशितमस्ति। अत्र प्रसाद गुण वर्तते। सामाजिक स्थितिः कथमस्ति तद् आधारीकृत्य कवि
काव्यं लिखति स्म। अत्र लेखनी एका कविता वर्तते। कथं स्वस्य हस्तात् पतिता इयं लेखनी तां तं विषयम् आधारीकृत्य कविः लेखनी इति कवितां लिखितवन्तः। कविः लिखितवान् अस्मिन् विषये भवान् सम्यक् आलोचितवान्। पुनश्च समस्यापूर्ति अत्र अपि वर्तते। तत्र धनुर्भंग भवति एका अत्र कविता अपि वर्तते। तत्र परिशेषे शेषशोणितम् इति लघुकाव्यं कविना विरचितम् अस्ति, शास्त्रीय धारया विरचितम् अस्ति। तत्र वेङ्कटेशस्य स्तुतिः अत्र वर्तते। पुनश्च अत्र शीर्षक चतुष्टयं वर्तते। तत्र जयतु मूर्तिमिति सुरभारती संस्कृत भाषायाः प्रशंसा वर्तते। पुनश्च सूर्यार्घं भवति। तत्र 21 पद्यानि। काकः कथम् अयं काकः शयनरतान् जनान् चेतयति अस्मिन् विषये अत्र वर्णितमस्ति। 11 श्लोकाः सन्ति। पुनश्च भ्रातृभक्ति रामचन्द्रस्य जीवनीम् आधारीकृत्य तत्र भरतस्य लक्ष्मणस्य कथं भ्रातृभक्तिः वर्तते अस्मिन् विषये कविना वर्णितमस्ति। उपदेश द्विशति इति भवति अन्तिमं काव्यम्। अत्र 250 श्लोकाः सन्ति, अनुष्टुप् छन्दसा विरचितम्। तत्र सामाजिक स्थितिम् आधारीकृत्य कविना विरचितम् इदम्। पुनश्च अप्रकाशितेषु काव्येषु तत्र त्रिरङ्गम्, मानसहंसः, भारत प्रशस्यम् एवं प्रकारेण त्रीणि काव्यानि सन्ति, येषाम् इदानीं यावत् प्रकाशनं न भवति। अस्मिन् एषु काव्येषु वा कवेः कृतिषु कथं गवेषणाधारा भविष्यति अस्मिन् विषयेपि भवान् सम्यक् उक्तवान्। तत्र गवेषणाधारा विषये काव्यसौन्दर्यं, पुनश्च नायिकायाः सौन्दर्यं, पुनश्च देशभक्तिः वा तत्र मूल्यबोधः यद् एथिक्स् इति उच्यते NEP मध्ये। पुनश्च तुलनात्मकम् अध्ययनं कवेः काव्ययोः अस्मिन् विषये तत्र सम्यक् गवेषणं भविष्यति इति भवान् उक्तवान्। अत्र मन्ये ये सर्वे छात्राः, शोधछात्राः, गवेषकाः अपि च मार्गदर्शकाः अत्र संयोजिताः सन्ति, समेषाम् उपकाराय भविष्यति अयं विषयः इति हेतु भवान् महान् परिश्रमं कृत्वा विषयम् उपस्थापितवान् इति हेतु व्यासश्री परिवार पक्षतः भवतां कृते साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च आगामिनि भानुवासरे यदि कः कार्यक्रमः भविष्यति, यदि कापि सूचना वर्तते तर्हि अस्माकं समन्वयकाः दास्यन्ति इदानीम्। धन्यवादाः प्रशान्तकुमार मोहला महोदयः। संस्कृत भुवनेश्वर करसरमाण संस्कृत परिवारस्य जनः न केवलं संस्कृत परिवारस्य किन्तु आदर्श संस्कृत सेवकस्य महान्तं परिचयं ते दत्तवन्तः। यतोहि यस्य गृहे सर्वे संस्कृतज्ञाः संस्कृतं वृत्तिरूपेण स्वीकृत्य एव कार्यं कुर्वन्ति, इतोपि आनन्दस्य विषयः नास्ति। ते तु उत्कलीयाः, तदर्थं वयं गर्विताः। वस्तु तत्र गवेषणाधाराक्रमे बहूनां विषयाणामेव पर्यालोचनं जातं। तत्र इदानीं तु इंटरडिसिप्लिनरी गवेषणमपि कर्तुं शक्यते। यथा तेषां नीतिग्रन्थः वर्तते, उपदेशशतकं तत्र द्विशततः अधिकाः श्लोकाः सन्ति। तदर्थं तेन सह भर्तृहरिनीतिशतकस्य तुलनात्मकम् अध्ययनं, तत्र सामाजिकपक्षः कः अस्ति, आर्थिकपक्षः कः अस्ति इति अनयोरपि तुलना कर्तुं शक्यते। पुनश्च यदा तु वेङ्कटेशशतकं तैः लिखितं, तेषां वेङ्कटेशशतकं, पुनश्च अस्माकं जगन्नाथशतकम्, अनयोः मध्ये अपि तुलनात्मकम् अध्ययनं कर्तुं शक्यते। तत्र आध्यात्मिकदृष्ट्या सामाजिकदृष्ट्या एव तुलनात्मकम् अध्ययनं कर्तुं शक्यते। इमे विषयाः अत्र तु प्रायशः बहवः गवेषकाः छात्राः सन्ति। सुशान्तः वर्तते, शोभा अस्ति, अन्येपि छात्राः सन्ति। अतः ते तु तं विषयं स्वीकृत्य किमपि कर्तुं प्रभवन्ति। अन्यथा तेषाम् अप्रकाशितग्रन्थम् आनीय तस्य प्रकाशनयोग्यं विधाय तत्र सामाजिकपक्षः यः वर्तते तस्यापि उद्घाटनं करणीयमस्ति। अस्तु, आगामिनि भानुवासरे अहं पश्यामि यदि रेवा प्रसाद द्विवेदी महोदयानां काव्यस्य उपरि चर्चा भविष्यति तर्हि वयं चर्चां करिष्यामः। अन्यथा सुनीता महोदया विवेकानन्दस्य उपरि पर्यालोचनं कर्तुम् इच्छति, यदि समयः भविष्यति तर्हि तत् करिष्यामः। अस्तु, इदानीं शान्तिपाठस्य कालः समागतः। पण्डा महोदयाः सन्ति, ते सम्प्रार्थन्ते, शान्तिमन्त्रम् उपस्थापयन्ति। उमाकान्तपण्डा।
श्रीगुरुभ्यो नमः। हरिः ओम्। स्वस्ति प्रजाभ्यो परिपालयन्तम् न्यायेन मार्गे नमहि महिषा वो ब्राह्मणेभ्यो शुभमस्तु नित्यं लोका समस्ता सुखिनो भवन्तु। ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। इदानीं सर्वे उद्घाटयन्तु। वयं तावत् शान्तिमन्त्रम् उपस्थापयामः। इतः पूर्वम् एका सूचना वर्तते। नारायण महोदयाः सन्ति अस्माकं केरलदेशीयाः ये कवयः सन्ति अर्वाचीनः कवयः तेषाम् उपरि अपि गवेषणाधारं भविष्यति। तो अहं मम प्रार्थना यदि केऽपि तथा विद्वांसः सन्ति वक्तुम् इच्छन्ति तर्हि भवान् कृपया एव संयोजयन्तु। अन्यथा भवान् अपि कदाचित् एकं व्याख्यानं प्रयच्छन्तु। केरलदेशे अर्वाचीन संस्कृत साहित्य मुरैकृत्य या धारा वर्तते तस्य परिचयात्मकमेव ये व्याख्यानं भवान् प्रयच्छतु। अस्तु तर्हि इदानीं सर्वे उद्घाटयन्तु। वयं सर्वे मिलित्वा विश्वकल्याणाय एव प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। नवीन विषय